शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये आपतापमहत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् आर्तानामार्तिहन्तारं वीतानां वीतिनाशनं द्विषतां कालदण्डन्तं रामचन्द्रं नमाम्यहम् मनोज्जपं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वादात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकम् अक्षरं पुंसां महापातकनाशनम् इत्यार्षे रामायणे आदिकाव्ये सुन्दरकाण्डे पञ्चपञ्चाशत् सर्गः இருக்கு ஆரம்பிக்கலாம். ராமச்சந்திரன் audibility is not there. பாருங்க என்ன பிரபுதா கிளியரா இருக்கா? இருக்கு. இப்ப audibility இருக்கு. நடுவுல கொஞ்சம் டிஸ்டர்ப் ஆச்சு. ஆல்ரைட். நீங்க ஆரம்பிங்க. நான் ரெடி எடுத்து வச்சுருக்கேன். வாய்ஸ் on வாய்ஸ். Ramchandran, voice is still not audible. வாய்ஸ் இது வரலையா? அது இப்ப வருது. இப்ப right now it is coming. ஓகே ஓகே. ஏதாவது லூஸ் கனெக்ட் இது மாதிரி இருக்கு. விட்டு விட்டு வருது. இல்ல இது ஐ வில் ஜஸ்ட் இதுல ஒரு ஸ்மால் இது விட்டு போச்சு. ஓகே ஓகே ஓகே, நோ வரிஸ். अथ पञ्चपञ्चाशः सर्गः। लङ्कां समस्तां सन्दीप्य लाङ्गूलाग्निं महाबलः निर्वापयामास तदा समुद्रे हरिसत्तमः। सन्दीप्यमानां विध्वस्तां त्रस्तरक्षोगणां पुरीम् अवीक्ष्य हनुमान् लङ्कां चिन्तयामास वानरः। तस्याभूत् सुमहांस्त्रासः कुत्सा चात्मन्यजायत। लङ्कां प्रदहता कर्म किं स्वित्कृतमिदं मया। धन्यास्ते पुरुषश्रेष्ठा ये बुद्ध्या कोपमुत्थितं निरुन्धन्ति महात्मानो दीप्तमग्निमिवाम्भसा। क्रुद्धः पापं न कुर्यात् कः क्रुद्धो हन्यात् गुरूनपि
क्रुद्धः परुषया वाचा नरः साधूनधिक्षिपेत् वाच्या वाच्यं प्रकुपितो न विजानाति कर्हिचित् नाकार्यमस्ति क्रुद्धस्य नावाच्यं विद्यते क्वचित् यः समुत्पतितं क्रोधं क्षमयैव निरस्यति यथोरगस्त्वचञ्जीर्णां स वै पुरुष उच्यते धिगस्तु मां सुदुर्बुद्धिं निर्लज्जं पापकृत्तमम् अचिन्तयित्वा तां सीतामग्निदं स्वामिघातुकम् यदि दग्धा त्वियं लङ्का नूनमार्यापि जानकी दग्धा तेन मया भर्तुर्हतं कार्यमजानत यदर्थमयमारम्भस्तत्कार्यमवसादितं मया हि दहता लङ्कां न सीता परिरक्षिता ईषत्कारमिदं कार्यं कृतमासीन्न संशयः तस्य क्रोधाभिभूतेन मया मूलक्षयः कृतः विनष्टा जानकी नूनं नह्यदग्धः प्रदृश्यते लङ्कायां कश्चिदुद्देश्यः सर्वा भस्मीकृता पुरी यदि तद्विहतं कार्यं मम प्रज्ञा विपर्ययात् इहैव प्राणसन्न्यासो ममापि ह्यद्य रोचते किमग्नौ निपतां यद्य आहुस्विद्बडबामुखे शरीरमाहु सत्त्वानां दद्मि सागरवासिनां कथं हि जीवता शक्यो मया द्रष्टुं हरीश्वरः तौ वा पुरुषशार्दूलौ कार्यसर्वस्वघातिना मया खलु तदेवेदं रोषदोषात् प्रदर्शितं प्रथितं त्रिषु लोकेषु कपित्वमनवस्थितम् धिगस्तु राजसंभावमनीशमनवस्थितम् ईश्वरेणापि यद्रागान्मया सीता न रक्षिता विनष्टायां तु सीतायां तावुभौ विनशिष्यतः तयोर्विनाशे सुग्रीवः सबन्धुर्विनशिष्यति एतदेव वचः श्रुत्वा भरतो भ्रातृवत्सलः धर्मात्मा सह शत्रुघ्नः कथं शिक्ष्यति जीवितुम् इक्ष्वाकुवंशे धर्मिष्ठे गते नाशमसंशयम् भविष्यन्ति प्रजाः सर्वाः शोकसन्तापपीडिताः तदहं भाग्यरहितो लुप्तधर्मार्थसङ्ग्रहः रोषदोषपरीतात्मा व्यक्तं लोकविनाशनः इति चिन्तयतस्तस्य निमित्तान्युपपेदिरे पूर्वमप्युपलब्धानि साक्षात् पुनरचिन्तयत् अथवा चारु सर्वाङ्गी रक्षिता स्वेन तेजसा न नशिष्यति कल्याणी नाग्निरग्नौ प्रवर्तते न हि धर्मात्मनस्तस्य भार्याममिततेजसः स्वचारित्राभिगुप्तां तां स्प्रष्टुमर्हति पावकः नूनं रामप्रभावेन वैदेह्याः सुकृतेन च यन्मां दहनकर्मायं नादहद्धव्यवाहनः त्रयाणां भरतादीनां भ्रातॄणां देवता च य रामस्य च मनः कान्ता सा कथं विनशिष्यति यद्वा दहनकर्मायं सर्वत्र प्रभुरव्ययः न मे दहति लाङ्गूलं कथमार्यां प्रधक्ष्यति पुनश्चाचिन्तयत्तत्र हनुमान् विस्मितस्तदा हिरण्यनाभस्य गिरेर्जलमध्ये प्रदर्शनम् तपसा सत्यवाक्येन अनन्यत्वाच्च भर्तरि अपि सा निर्दहेदग्निं न तामग्निः प्रधक्ष्यति स तथा चिन्तयंस्तत्र देव्या धर्मपरिग्रहं शुश्राव हनुमान् वाक्यं चारणानां महात्मनाम् अहो खलु कृतं कर्म दुष्करं हि हनूमता अग्निं विसृजताभीक्ष्णं भीमं राक्षसवेश्मनि प्रपलायितरक्षस्त्री बालवृद्धसमाकुल जनकोलाहलाद्माता क्रन्दन्ती वाद्रिकन्दरे दग्धेयं नगरी सर्वा साट्टप्राकारतोरणा जानकी न च दग्धेति विस्मयोद्भुत एव नः सनिमित्तैश्च दृष्टार्थैः कारणैश्च महागुणैः ऋषिवाक्यैश्च हनुमानभवत् प्रीतमानसः ततः कपिः प्राप्तमनोरथार्थस्तामक्षतां राजसुतां विदित्वा प्रत्यक्षतस्तां पुनरेव दृष्ट्वा प्रतिप्रयाणाय मतिं चकार
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे पञ्चपञ्चाशः सर्गः। अथ षट्पञ्चाशः सर्गः। ततस्तु शिंशुपामूले जानकीं पर्युपस्थिताम् अभिवाद्याब्रवीद्दिष्ट्या पश्यामि त्वामिहाक्षताम्। ततस्तं प्रस्थितं सीता वीक्षमाणा पुनः पुनः भर्तृस्नेहान्वितं वाक्यं हनुमन्तमभाषत। काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्नयशस्यस्ते बलोदयः। शरैस्तु सङ्कुलां कृत्वा लङ्कां परबलार्दनः मां नयेद्यदि काकुत्स्थः तत्तस्य सदृशं भवेत्। तद्यथा तस्य विक्रान्तमनुरूपं महात्मनः भवत्याह वशूरस्य तथा त्वमुपपादय। तदर्थोपहितं वाक्यं प्रसृतं हेतुसंहितं निशम्य हनुमांस्तस्या वाक्यमुत्तरमब्रवीत्। क्षिप्रमेष्यति काकुत्स्थो हर्यवृक्षप्रवरैर्वृतः यस्ते युधि विजित्यारीन् शोकं व्यपनयिष्यति। एवमाश्वास्य वैदेहीं हनुमान् मारुतात्मजः गमनाय मतिं कृत्वा वैदेहीमभ्यवादयत्। ततः स कपिशार्दूलः स्वामि सन्दर्शनोत्सुकः आरुरोह गिरिश्रेष्ठमरिष्टमरिमर्दनः। तुङ्गपद्मकजुष्टाभिर्नीलाभिर्वनराजिभिः सोत्तरीयमिवाम्भोदैः शृङ्गान्तरविलम्बिभिः बोध्यमानमिव प्रीत्या दिवाकरकरैः शुभैः उन्मिषन्तमिवोद्धूतैर्लोचनैरिव धातुभिः तोयौघनिस्वनैर्मन्द्रैः प्राधीतमिव पर्वतं प्रगीतमिव विस्पष्टैर्नानाप्रस्रवणस्वनैः देवदारुभिरत्युच्चैरूर्ध्वबाहुमिव स्थितं प्रपातजलनिर्घोषैः प्राकृष्टमिव सर्वतः वेपमानमिव श्यामैः कम्पमानैः शरद्घनैः वेणुभिर्मारुतोद्धूतैः कूजन्तमिव कीचकैः निःश्वसन्तमिवामर्षात् घोरैराशीविषोत्तमैः निहारकृतगम्भीरैर्ध्यायन्तमिव गह्वरैः मेघपादनिभैः पादैः प्रक्रान्तमिव सर्वतः जृम्भमाणमिवाकाशे शिखरैरभ्रमालिभिः कूटैश्च बहुधा कीर्णैः शोभितं बहुकन्दरैः सालतालाश्वकर्णैश्च वंशैश्च बहुभिर्वृतम् लतावितानैर्विततैः पुष्पवद्भिरलङ्कृतं नानामृगगणाकीर्णं धातुनिश्चन्दभूषितं बहुप्रस्रवणोपेतं शिलासञ्चयसङ्कटं महर्षियक्षगन्धर्वकिन्नरोरगसेवितं लतापादपसङ्घातं सिंहाध्युषितकन्दरं व्याघ्रसङ्घसमाकीर्णं स्वादुमूलफलद्रुमं तमारुरोह हनुमान् पर्वतं पवनात्मजः रामदर्शनशीघ्रेण प्रहर्षेणाभिचोदितः तेन पादतलाक्रान्ता रम्येषु गिरिसानुषु सघोषाः समशीर्यन्त शिलाश्चूर्णीकृतास्ततः सतमारुह्य शैलेन्द्रं व्यवर्धतमहाकपिः दक्षिणादुत्तरं पारं प्रार्थयन् लवणाम्भसः अधिरुह्य ततो वीरः पर्वतं पवनात्मजः ददर्श सागरं भीमं मीनोरगनिषेवितं समारुतैवाकाशं मारुतस्यात्मसम्भवः प्रपेदे हरिशार्दूलो दक्षिणादुत्तरां दिशं प्रराससहतैर्भूतैः प्रविशन् वसुधातलं कम्पमानैश्च शिखरैः पतद्भिरपि च द्रुमैः तस्योरुवेगोन्मथिताः पादपाः पुष्पशालिनः निपेतुर्भूतले रुग्णाः शक्रायुधः कन्दरान्तरसंस्थानां पीडितानां महौजसां सिंहानां निनदो भीमो नभो भिन्दन् सशुश्रुवे
स्रस्तव्या विद्धवसना व्याकुलीकृतभूषणाः विद्याधर्यः समुत्पेतुः सहसा धरणीधरात् अतिप्रमाणा बलिनो दीप्तजिह्वा महाविशाः निपीडितशिरोग्रीवा व्यवेष्टन्तमहाहयः पीडितं तं नगवरं त्यक्त्वा गगनमास्थिताः स च भूमिधरः श्रीमान् बलिना तेन पीडितः सवृक्षशिखरोदग्रः प्रविवेश रसातलम् दशयोजनविस्तारस्त्रिंशद्योजनमुच्छ्रितः धरण्यां समतां जातः स बभूव धराधरः सलिलङ्घैषुर्भीमं सलीलं लवणार्णवं कल्लोलास्फालवेलां तमुत्पपातनभो हरिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 56 सर्गः। स्वस्तिप्तराज परिपालयन्तां न्यायेन मार्गेण महीमहिंसा गोब्राह्मणेभ्यो शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्या पृथिवी तच्चालिनी तेषोऽयं शोभरहितो ब्राह्मणाः सन्तु निर्भयाः लाभस्तेषां चयस्तेषां कुतस्तेषां पराजयः येषां निवरश्यामो हृदयस्थो जनार्दनः। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः। मंगलम कौसलेन्द्राय महनीय ज्ञाब्दये चक्रवर्ती तनुजाय सर्वभौमाय मंगलम।